संवाचं प्रपदे मनोजजोः प्रपदे साम प्राणं प्रपदे चक्षुः श्रोत्रं प्रपदे भागोजः सहोजो मयि प्राणापानौ जन्मे छिद्रं चक्षुभो हृदयस्य मनसो वातितीर्णं बृहस्पतिं मे तद्दधातु भवतु भुवनस्य जस्पतिः भूर्भुवः स्वः कया नश्चित्र आभुवदूति सदा वृदः सखा कया सचिष्ठया वृता कस्त्वा सत्यो मदानामगो ईशो मत्सदन्दसः दृढाचिदारुजे वसु अभिघुणः सखीनामविता चरित्रेणां सतं भवास्योतिभिः कया त्वन्नौर्त्या विभ्रमन्दसे बृहन् कयास्तोत्रिभ्य आवर इन्द्रो विश्वस्य राजति सन्नो अस्तु द्विपदे सञ्चतुष्पदे सन्नो मित्रः संवरुणः सन्नो भवतुर्जमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः सन्नो वातः पवतागु सन्नस्तपतु सूर्यः नो अविवरिगतो अहानि सम्भवन्तु नः सगो रात्रिः प्रतिधीयताम् सन्न इन्द्राग्निभवतामभूभिः सन्न इन्द्रावरुणारातभ्य सन्न इन्द्रापूषणा वाजसातौ समिन्द्रा सोमा सुविताय संजो षण्णो देवीरविष्टयापो भवन्तु पीतये संजोरविस्रवन्तु शोना पृथिवीनो भवान् ऋचरा निवेशनी जचानः सर्मसप्र आपो चामयो वस्तान ऊर्जे ददातना महेरणाय चक्षन् जो वः शिवतमो रसस्तस्य वाजयते अना उशतिरिव मातरा तस्मारङ्गमामवो चक्षछयाय चिन्वत् अपोजन यथा चनाद्योः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः लोकदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि धृते दृगो हमा मित्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्षन्तां मित्रस्य हं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्षामय धृते दृगो हमा जोक्ते सन्दृशिजे व्यासं जोक्ते सन्दृशिजे व्यासं नमस्ते हरसे शोर्षिखे नमस्ते अस्तुर्षिखे अन्यास्ते अस्मतपन्तु एतया पावको अस्मभ्यगो शिवो वव नमस्ते अस्तु विदुते नमस्ते स्तनयिक्न नमस्ते भगवन्नस्तु जतः स्वः समीह जतो यतः समीहसे ततो नो अभयं कुरु षण्णः कुरु प्रजाभ्यो भयन्न पशुभ्यः मित्रियान आपो कथयः सन्तु दुर्मित्रिया तस्मै सन्तु जोष्मान् द्वेष्टि चञ्च वै दिग्मः तच्चक्षुर्देवहितं पुरस्तात् शुक्रमुच्चर पश्येम शरदः शतं जीवेम शरदः शतगो सृडुयाम शरदः शतं बभ्रवाम शरदः शतमदीनाः श्याम शरदः शतं भूयश्च शरदः शतात् ॐ भ्रः ब्रौं ब्रैं ब्रूं भ्रीं भ्रां श्रीरावे नमः शैविकेयो महाग्रीवो राहुर्नाम महाग्रह ज्योतिषां च प्रवर्धन्ते राहु शान्तिर्ददातु मे श्रीराहु ग्रह प्रियतां सुप्रसन्नो वरदो भवतु।